संसारमोहन गणेशकवचम्। श्रीविष्णुरुवाच संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहती देवो लम्बोदरः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतमिदं मुने। ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकम् 32 मन्त्रो ललाटं मे सदावतु। ॐ ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं तालूकं पातु विघ्नेशः सन्ततं धरणीतले। ॐ ह्रीं श्रीं क्लीमिति सन्ततं पातु नासिकाम्। ॐ गौं गं शूर्पकर्णाय स्वाहा पात्वधरं मम दन्तानि तालुकां जिह्वां पातु मे षोडशाक्षरः। ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदावतु। ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदावतु। ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु। ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु। ॐ क्लीं ह्रीमिति कङ्कालं पातु वक्षस्थलं च गम् करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत् प्राच्यां लम्बोदरः पातु आग्नेयां विघ्ननायकः दक्षिणे पातु विघ्नेशो नैऋत्यान्तु गजाननः पश्चिमे पार्वतीपुत्रो वायुव्यां शङ्करात्मजः कृष्णस्यां षष्ठोत्तरे च परिपूर्णतमस्य च ऐशान्यामेकदन्तश्च हेरम्बः पातु चोर्ध्वतः अधो गणाधिपः पातु सर्वपूज्यश्च सर्वतः स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः कथितं गणनाथस्य सर्वमन्त्रौघविग्रहं संसारमोहनं नाम कवचं परमाद्भुतं परं वरं सर्वपूज्यं सर्वसङ्कटतारणम् इति ब्रह्मवैवर्ते गणपतिखण्डे संसारमोहनं नाम गणेशकवचम्।